अथ श्री हनुमान मंगल स्तोत्रम्। वैशाखे मासि कृष्णायां दशम्यां मन्दवासरे पूर्वभाद्रप्रभूताय मङ्गलं श्री हनुमते करुणारस्वरूपाय फलापूपप्रियाय च नानामाणिक्यहाराय मङ्गलं श्री हनुमते सुवर्चलाकलत्राय चतुर्भुजधराय च उष्ट्रारूढाय वीराय मङ्गलं श्री हनुमते दिव्यमङ्गलदेहाय पीताम्बरधराय च तप्तकाञ्चनवर्णाय मङ्गलं श्री हनुमते भक्तरक्षणशीलाय जानकीशोकहारिणे ज्वलत्पावकनेत्राय मङ्गलं श्री हनुमते पम्पातीरविहाराय सौमित्रिप्राणदायिने सृष्टिकारणभूताय मङ्गलं श्री हनुमते रम्भावनविहाराय गन्धमादनवासिने सर्वलोकैकनाथाय मङ्गलं श्री हनुमते पञ्चाननाय भीमाय कालनेमिहराय च कौण्डिन्यगोत्रजाताय मङ्गलं श्री हनुमते इति स्तुत्वा हनुमन्तं नीलमेघो गतव्यथः प्रदक्षिणनमस्कारान् पञ्चवारं चकार सः। श्रीगजेन्द्रमोक्ष। श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितम्। गजेन्द्र उवाच ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवम् यः स्वात्ममिदं निजमाययार्पितं क्वचिद्विभातं क्वच तत्विरोहितम् अविद्रदिक्साक्षुभूयं तदीक्षते स आत्ममूलोऽवतमात्परात्परः कालेन पञ्चत्वमितेषु कृत्स्नसु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीदगहनं गभीरं यस्तस्य पारे विविराजते विभुः न यस्य देवारिषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुं यथा नटश्चाकृतिभिर्व्यचेष्टतो दुरत्ययानुक्रमणः समावतु दृग्दिक्षयो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमव्रणं वने भूतात्मभूता सुहृदः समे गतिः न विद्यते यस्य न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवायः स्वमायया तान्यनुकालमृक्षते तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपक्षिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वाङ्गमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणारडिच्छन्नचिदुष्मपाय तक्षोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि
मादृक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो ललाय स्वांसेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मातजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यन्धर्मकामार्थविमुक्तकामा भजन्त इष्टां गतिमाप्नुवन्ति किन्त्वाशिशोराप्त्यपि देहमव्यं करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परमं परेश मध्यात्ममाध्यात्मितयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूर अनन्तमद्यां परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन फल्ग्वा च कलया कृतः यथार्चिसोग्रः सवितुर्गभस्थयो निर्यान्ति सन्न्यासकृतः स्वरोचिषः तथा यतोऽहं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यङ् न स्त्री न षण्डो न पुमान् जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्या इच्छामि कालेन न यश्च विप्लव तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मामनजं ब्रह्म प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहं नमो नमस्तुभ्यं सह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणामनवाप्यवर्मणे नायं वेद स्वमात्मानं यच्छक्त्याहं धिया हतं तं दुरात्ययमाहात्म्यं भगवन्तमितोऽस्म्यहं श्रीशुकदेव उवाच गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिधाभिमानः नैते यदोपशस्त्रिपुनिर्खिलात्मकत्वात् तत्राखिलामर्मयो हरिराविराशित तं दद्वदार्पमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयः सह संस्तुवद्भिः छन्दोमयेन गरुडेन समूह्यमान चक्रायुधोऽभ्यगमदास्तु यतो गजेन्द्रः सोऽन्तस्य रुबलेन गृहीत आर्तो दृष्ट्वा गुरुत्वमतिहरिं ख उपात्मचक्रम् उच्छिप्य साम्बुजकरं गिरमाह कृच्छा नारायणाखिलगुरो भगवन्नमस्ते तं विच्छपीडितमजः सहसावतीर्य सग्राहमासु सरसः कृपजोज्वहार ग्रहाद्विपाटितमुखादरिणां गजेन्द्रं सम्पश्यतां हरिरमुमुच दुस्त्रियणाम् इति श्रीगजेन्द्रमोक्षम्। श्रीव्यासकृतपितृस्तोत्रम् जाबालिरुवाच गुरुन्वद्महाभाग वेदव्यास जगद्गुरु गुरुणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुः ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः पत्न्यः पितामहादीनां
तथैव गुरुवः स्मृतः। एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति। यत्नातु पितरं यस्तु क्रियत्पुण्यं च कारयेत् स तप्तपुण्यफलं कोटि गुणमाप्नोत्यसंशयः। शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवं येन तुष्टाव पितरं सतम्। श्रीरुचिकृतपितृस्तोत्रम्। रुचिरुवाच अर्चितानाममूर्तानां पितॄणां दिव्यतेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तां नमस्यामि कामदां। मन्वादीनां मुनीन्द्राणां सूर्यचन्द्रमसोस्तथा ता नमस्याम्यहं सर्वान् पितॄनप्सु दधावपि। नक्षत्राणां ग्रहाणां च वायज्ञोर्नभसस्तथा द्यावा पृथिव्योस्तथा ता नमस्यामि कृताञ्जलि। देवर्षीणां जनिन्त्रिश्च सर्वलोकनमस्कृताम् अक्षयस्य सदा दात्रीं नमस्याहं कृताञ्जलिः। प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारानपि त्रिगणान् योगमूर्तिधरास्तथा नमस्यामि सदा सोमं पितरं जागतामहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि प्रीतानहम्। अग्निसोममयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यः यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः। श्रीब्रह्माकृतं पितृस्तोत्रम्। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः। सदा पराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं ये लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थं स्नानं तपोहोम जयादितस्य दर्शनं महागुरोश्च गुरुवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तत्त्वान् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं। नानापकर्मं कृत्यापि यस्तोति पितरं सुतः स ध्रुवं प्रतिधायैव प्रायश्चितं सुखी भवेत्। पितुः प्रीतिकरो नित्यं
सर्वकर्माण्यथार्हति इति ब्रह्माकृतं पितृस्तोत्रं सम्पूर्णम्। स्वधास्तोत्रम्। ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नाये भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वा रत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य च। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभेच्छाद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् स्वाध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्यां त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलप्रदा। बहिर्गच्छ मन्मनसः पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे। नित्या त्वं नित्यस्वरूपासि गुणरूपासि सुव्रते आविर्भावस्थिरो भावः सृष्टो च प्रलये तव। ॐ स्वस्तिश्च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्देवे षट्प्रशस्ताश्च कर्मिणां पुरासिस्त्वं स्वधा गोपी गोलोके राधिका सखी। घृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता इत्येव मुक्ताश ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः तदा प्रीतिभ्यः प्रददौ तामेव कमलाननां। तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिता। स्वधास्तोत्रमिदं पुण्यं यः शृणोति समाहितः सः स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। इति ब्रह्मवैवर्तमहापुराणे प्रकृतिखण्डे ब्रह्माकृतं स्वधास्तोत्रं सम्पूर्णम्। नारायणकवच राजोवाच यया गुप्तसहस्राक्षः सवाहनरिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बभुजे श्रियं। भगवस्तन्ममाख्याहि वर्म नारायणात्मकं कथः तथा यिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमनः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्रौदङ्मुखः कृतस्त्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म संह्योदभयागते पादयोर्जानुरुद्वोर्ध रुदरे हृद्यथोरसे। मुखे शिरस्यानुपूर्वादो कारादिनी विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करं न्यासं ततः कुर्याद् द्वादशाक्षरविद्यया प्रणवादीयकारान्त मङ्गुल्यङ्गुष्ठपर्वसु। न्यसेदृद ओङ्कारं विकारमनुमूर्धनि साकारं तु भ्रुवोर्मध्ये आकारं शिखया दशेत्। वेकारं नेत्रयोर्जुञ्जा ओङ्कारं सर्वसन्धिषु मकारं मस्त्रमिहुदिक्षि मन्त्रमूर्धिर्भवेदबुधः। सविर्गसङ्गफलन्तं तत् सर्वदिक्षु
विनिर्देशे ॐ विष्णवे नमः इति। आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिर्भिर्युतं विद्या तेजस्तपो मूर्तिं मिमं मन्त्रमुदाहरेत्। ॐ हरिविर्दध्यानं मम सर्वरक्षां नस्ताङ्गगृहे पद्मः पतेङ्गदष्टो दरारिचर्माशिगदेषु च पाषाणदधानोष्टगुणोष्टबाहुः जलेषु मा रक्षतुमर्त्यमूर्ति यार्दो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवा मनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गष्ट्वटव्याजिमुखादिषु प्रभु पाया नृसिंहो सुरयूथपारिः विमुच्यतो यस्य महाटहासं दिशो विनेदुर्यपतंश्च गर्भः रक्षत्वशो माध्वनियज्ञकल्पः स्वदंष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटे स्वथद्विप्रवासे सलक्ष्मणोऽव्याभरताग्रजोऽस्मान् मामोग्रधर्मादखिलात् प्रामात् नारायणः पातु नरश्च हासात् दत्तस्तयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धनात् सनत्कुमारोऽवतु कामदेवार्ध यशीर्षामापथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्त कुर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पार्थपथ्याद् द्वन्द्वाद्भयादृशभो निर्जितात्मा यज्ञश्च लोकादवतात् जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रयातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रतारभ्यात् गोविन्द आसङ्गवमाप्तवेणुः नारायणप्राण उदात्तशक्तिः मर्धन्दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उदार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्य प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्ता नलतिग्ननेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धरिसेनमासु कच्छं यथावात् सखो हुताशः गदे सनिस्पर्शन विमुस्फुलिङ्गे निष्पिण्ढि निष्पिण्ढजिदप्रियासि कुष्माण्डवैनायकयक्षरक्षो भूतग्रहाचूर्णचूर्णयारिन् त्वं यातु धानप्रमथ प्रेतमात्रे पिशाच विप्रग्रहघोरदृष्टिन् दरेन्द्रविद्रावकृष्टपूरितो भीमस्वनुर्हृदयानि कम्पयन् त्वन्तिग्मधारा शिवराशिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चर्मं च छन्द्रछायद्विषामन् द्विषामघोनां हरपापचक्षुषां यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो निभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो होभ्य एव वा सर्वाण्येतानि भग्नाम रूपांस्त्रकीर्तिनाथ प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकः गरुडो भगवान् स्तोत्र तोभश्छन्दोमयः प्रभु रक्षत्वशेषः कृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरे नाम रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्यनानेन नः सर्वे यान्तु न समुमाद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषाणायुद्धलिङ्गाख्या धत्ते शक्ति स्वमायया
तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुः दिक्षुर्ध्वमनदः समान्ता दन्तर्बहिर्भगवान् नरसिंहः प्रहापयां लोकभयं स्वनेन ग्रहस्थसमस्ततेजः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्य जसाञ्जेन दंशितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदावां संस्पृशे सद्यः साध्वसात् स विमुच्यते न कुतश्चित् भयं तस्य विद्याधारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्या पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणयां स्वाङ्गं जाह्व स मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथः स्त्रीर्भिः वृतो यत्र द्विजक्षयः गगनान्यपततः सद्यः स विमानो हवाक्स्थिरः स वालखिल्यवचनां दस्थिन्यादाय विस्मितः प्राच्यस्य प्राचि सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच यः इदं शृणुयात् काले यो धारयति चादृतः नं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाश्चथ क्रतुः त्रैलोक्यलक्ष्मी बुभुजे विनिर्जित्य मृधेशुरान् वैशाखे मासि कृष्णायां दशम्यां मन्दवासरे पूर्वभाद्रप्रभूताय मङ्गलं श्रीहनुमते करुणारस्वरूपाय फलापूपप्रियाय च नानामाणिक्यहाराय मङ्गलं श्रीहनुमते सुवर्चलाकलत्राय चतुर्भुजधराय च उष्ट्रारूढाय वीराय मङ्गलं श्रीहनुमते दिव्यमङ्गलदेहाय पीताम्बरधराय च तप्तकाञ्चनवर्णाय मङ्गलं श्रीहनुमते भक्तरक्षणशीलाय जानकीशोकहारिणे ज्वलत्पावकनेत्राय मङ्गलं श्रीहनुमते पम्पातीरविहाराय सौमित्रीप्राणदायिने सृष्टिकारणभूताय मङ्गलं श्रीहनुमते रम्भावनविहाराय गन्धमादनवासिने सर्वलोकैकनाथाय मङ्गलं श्रीहनुमते पञ्चाननाय भीमाय कालनेमिहराय च कौण्डिन्यगोत्रजाताय मङ्गलं श्रीहनुमते इति स्तुत्वा हनुमन्तं नीलमेघो गतव्यथः प्रदक्षिणनमस्कारान् पञ्चवारं चकार सः श्रीगजेन्द्रमोक्ष श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं गजेन्द्र उवाच ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवं यः स्वात्ममिदं निजमाययार्पितं क्वचिद्विभातं क्वच तत्विरोहितम् अविद्रदिक्साक्षुभूयं तदीक्षते स आत्ममूलोऽवतमात्परात्परः कालेन पञ्चत्वमितेषु कृत्स्नसु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीदगहनं गभीरं यस्तस्य पारे विविराजते विभुः न यस्य देवारिषयः पदं विदुर्जन्तुः पुनः कोर्हति गन्तुमीरितुं यथा नटश्चाकृतभिर्व्यचेष्टतो
दुरत्ययानुक्रमणः समावतु दृग्दिक्षयो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमव्रणं वने भूतात्मभूता सुहृदः समे गतिः न विद्यते यस्य न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवायः स्वमायया तान्यनुकालमृक्षते तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपक्षिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वाङ्गमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणारडिच्छन्नचिदुष्मपाय तक्षोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि माद्रिक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो ललाय स्वांसेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मातजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यन्धर्मकामार्थविमुक्तकामा भजन्त इष्टां गतिमाप्नुवन्ति किन्त्वाशिशोराप्त्यपि देहमव्यं करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परमं परेश मध्यात्ममाध्यात्मितयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूर अनन्तमद्यां परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन फल्ग्वाच कलया कृतः यथार्चिसोग्रः सवितुर्गभस्थयो निर्यान्ति सन्न्यासकृतः स्वरोचिषः तथा यतोऽहं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यङ् न स्त्री न षण्डो न पुमान् जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्या इच्छामि कालेन न यश्च विप्लव तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मामनजं ब्रह्म प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहम् नमो नमस्तुभ्यं सह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणामनवाप्यवर्मणे नायं वेद स्वमात्मानं यक्षक्त्याहं धिया हतं तं दुरात्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम् श्रीशुकदेव उवाच गजेन्द्रमुपवर्णितनिर्विशेषं
ब्रह्मादयो विविधलिङ्गभिधाभिमानः नैते यदोपशस्त्रिपुनिर्खिलात्मकत्वात् तत्राखिलामरमयो हरिराविराशित तं दद्वदार्पमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयः सह संस्तुवद्भिः छन्दोमयेन गरुडेन समूह्यमान चक्रायुधोऽभ्यगमदास्तु यतो गजेन्द्रः सोऽन्तस्य रस्यरुबलेन गृहीत आर्तो दृष्ट्वा गुरुत्वमतिहरिं ख उपात्मचक्रम् उच्छिप्य साम्बुजकरं गिरमाह कृच्छा नारायणाखिलगुरो भगवन्नमस्ते तं विच्छ पीडितमजः सहसावतीर्य सग्राहमासु सरसः कृपजोज्वहार ग्रहाद्विपाटितमुखादरिणां गजेन्द्रं सम्पश्यतां हरिरमुमुच दुस्त्रियणाम् इति श्रीगजेन्द्रमोक्षम्। श्रीव्यासकृतपितृस्तोत्रम्। जाबालिरुवाच गुरून्वद्महाभाग वेदव्यास जगद्गुरु गुरुणां तारतम्यञ्च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुः ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते यत्नातु पितरं यस्तु क्रियत्पुण्यं च कारयेत् स तप्तपुण्यफलं कोटि गुणमाप्नोत्यसंशयः। शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवं येन तुष्टाव पितरं सतम्। श्रीरुचिकृतपितृस्तोत्रम्। रुचिरुवाच अर्चितानाममूर्तानां पितॄणां दिव्यतेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तां नमस्यामि कामदां मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा ता नमस्याम्यहं सर्वान् पितॄनप्सु दधावपि नक्षत्राणां ग्रहाणां च वायज्ञोर्नभसस्तथा द्यावा पृथिव्योस्तथा ता नमस्यामि कृताञ्जलि देवर्षीणां जनिन्त्रीश्च सर्वलोकनमस्कृताम् अक्षयस्य सदा दात्रीं नमस्याहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारानपि त्रिगणान् योगमूर्तिधरास्तथा नमस्यामि सदा सोमं पितरं जागतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि प्रीतानहम् अग्निसोममयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः
पितृभ्य यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः। श्रीब्रह्माकृतं पितृस्तोत्रम्। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधक्षम्मिणे सुखाय सुखदाय च दुर्लभं मानुषमेदं ये लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थं स्नानं तपोहोम जयादितस्य दर्शनं महागुरोश्च गुरुवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तत्त्वान् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञता दिवाञ्छितं नानापकर्मं कृत्यापि यस्तोति पितरं सुतः सध्रुवं प्रतिधायैव प्रायश्चितं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति। इति ब्रह्माकृतं पितृस्तोत्रं सम्पूर्णम्। स्वधास्तोत्रम्। ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नाये भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य च। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभेच्छाद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् स्वाध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्यां त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलप्रदा। बहिर्गच्छ मन्मनसः पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे। नित्या त्वं नित्यस्वरूपासि गुणरूपासि सुव्रते आविर्भावस्थिरो भावः सृष्टो च प्रलये तव। ॐ स्वस्तिश्च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्देवे षट्प्रशस्ताश्च कर्मिणां पुरासिस्त्वं स्वधा गोपी गोलोके राधिका सखी। घृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता इत्येव मुक्ताश ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः तदा प्रीतिभ्यः प्रददौ तामेव कमलाननां। तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिता। स्वधास्तोत्रमिदं पुण्यं यः शृणोति समाहितः सः स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। इति ब्रह्मवैवर्तमहापुराणे प्रकृतिखण्डे ब्रह्माकृतं स्वधास्तोत्रं सम्पूर्णम्। नारायणकवच राजोवाच
यया गुप्तसहस्राक्षः सवाहनरिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बभुजे श्रियम् भगवस्तन्ममाख्याहि वर्मनारायणात्मकम् कथः ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमनः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्रौदङ्मुखः कृतस्त्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म संह्योदभयागते पादयोर्जानुरुद्वोर्ध रुदरे हृद्यथोरसे मुखे शिरस्यानुपूर्वादो कारादिनी विन्यसेत्। ॐ नमो नारायणायति विपर्ययमथापि वा करं न्यासं ततः कुर्याद् द्वादशाक्षरविद्यया प्रणवादीयकारान्त मङ्गुल्यङ्गुष्ठपर्वसु न्यसेदृदय ओङ्कारं विकारमनुमूर्धनि साकारं तु भ्रुवोर्मध्ये आकारं शिखया दशेत्। वेकारं नेत्रयोर्जुञ्जा ओङ्कारं सर्वसन्धिषु मकारं अस्त्रमिहुदिक्षि मन्त्रमूर्धिर्भवेदबुधः। सविर्गसङ्गफलन्तं तत्सर्वदिक्षु विनिर्देशे ॐ विष्णवे नमः इति। आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिर्भिर्युतं विद्या तेजस्तपो मूर्तिं मिमं मन्त्रमुदाहरेत्। ॐ हरिविर्दध्यानं मम सर्वरक्षां नस्ताङ्गगृहे पद्मः पतेङ्गदष्टो दरारिचर्माशिगदेषु च पाषाणदधानोष्टगुणोष्टबाहुः जलेषु मा रक्षतु मत्स्यमूर्ति यार्दो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवा मनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गष्ट्वटव्याजिमुखादिषु प्रभु पाया नृसिंहो सुरयूथपारिः विमुच्यतो यस्य महाटहासं दिशो विनेदुर्यपतंश्च गर्भः रक्षत्वशो माध्वनियज्ञकल्पः स्वदंष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटे स्वथद्विप्रवासे सलक्ष्मणोऽव्याभरताग्रजोऽस्मान् मामोग्रधर्मादखिलात् प्रामात् नारायणः पातु नरश्च हासात् दत्तस्तयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धनात् सनत्कुमारोऽवतु कामदेवार्ध यशीर्षामापथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्त कुर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पार्थपथ्याद् द्वन्द्वाद्भयादृशभो निर्जितात्मा यज्ञश्च लोकादवतात् जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रयातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रतारभ्यात् गोविन्द आसङ्गवमाप्तवेणुः नारायणप्राण उदात्तशक्तिः मर्धन्दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उदार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्य प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्ता नलतिग्ननेमि
भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धरिसेनमासु कच्छं यथावत् सखो हुताशः गदे सनिस्पर्शन विमुस्फुलिङ्गे निष्पिण्ढि निष्पिण्ढजिदप्रियासि कुष्माण्डवैनायकयक्षरक्षो भूतग्रहाचूर्णचूर्णयारिन् त्वं यातु धान प्रमथ प्रेतमात्रे पिशाच विप्रग्रहघोरदृष्टिन् दरेन्द्रविद्रावकृष्टपूरितो भीमस्वनुर्हृदयानि कम्पयन् त्वन्तिग्मधारा शिवराशिसैन्य मीश प्रयुक्तो मम छिन्धि छिन्धि चर्मं च छन्द्रछायद्विषामन् द्विषामघोनां हरपापचक्षुषां यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो निभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो होभ्य एव वा सर्वाण्येतानि भग्नाम रूपांस्त्रकीर्तिनाथ प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्र तोभश्छन्दोमयः प्रभु रक्षत्वशेषः कृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरे नाम रूपयानायुधानि नः बुद्धिन्द्रियः मनः प्राणान् पान्तु पार्षदभूषणः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्यनानेन नः सर्वे यान्तु न समुमाद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषाणायुद्धलिङ्गाख्या धत्ते शक्ति स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुः दिक्षुर्ध्वमनदः समान्ता दन्तर्बहिर्भगवान् नरसिंहः प्रहापयां लोकभयं स्वनेन ग्रहस्थसमस्ततेजः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्य जसाञ्जेन दंशितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदावां संस्पृशे सद्यः साध्वसात् स विमुच्यते न कुतश्चित् भयं तस्य विद्याधारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्या पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणयां स्वाङ्गं जाहो स मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रिभिः वृतो यत्र द्विजक्षयः गगनान्यपततः सद्यः स विमानो हवाक्स्थिरः स बालखिल्यवचनां दस्थिन्यादाय विस्मितः प्राच्यस्य प्राचि सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच यः इदं शृणुयात् काले यो धारयति चादृतः नं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाश्चथ क्रतुः त्रैलोक्यलक्ष्मी बुभुजे विनिर्जित्य मृधेशुरान् वैशाखे मासि कृष्णायां दशम्यां मन्दवासरे पूर्वभाद्रप्रभूताय मङ्गलं श्रीहनुमते करुणारस्वरूपाय फलापूपप्रियाय च नानामाणिक्यहाराय मङ्गलं श्रीहनुमते सुवर्चलाकलत्राय चतुर्भुजधराय च उष्ट्रारूढाय वीराय मङ्गलं श्रीहनुमते दिव्यमङ्गलदेहाय पीताम्बरधराय च तप्तकाञ्चनवर्णाय मङ्गलं श्रीहनुमते भक्तरक्षणशीलाय जानकीशोकहारिणे ज्वलत्पावकनेत्राय मङ्गलं श्रीहनुमते पम्पातीरविहाराय
सौमित्री प्राणदायिने सृष्टिकारणभूताय मङ्गलं श्रीहनुमते रम्भावनविहाराय गन्धमादनवासिने सर्वलोकैकनाथाय मङ्गलं श्रीहनुमते पञ्चाननाय भीमाय कालनेमिहराय च कौण्डिन्यगोत्रजाताय मङ्गलं श्रीहनुमते इति स्तुत्वा हनुमन्तं नीलमेघो गतव्यथः प्रदक्षिणनमस्कारान् पञ्चवारं चकार सः। श्रीगजेन्द्रमोक्ष। श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितम्। गजेन्द्र उवाच ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवम् यः स्वात्ममिदं निजमाययार्पितं क्वचिद्विभातं क्वच तत्विरोहितम् अविद्रदिक्साक्षुभूयं तदीक्षते स आत्ममूलोऽवतमात्परात्परः कालेन पञ्चत्वमितेषु कृत्स्नसु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीदगहनं गभीरं यस्तस्य पारे विविराजते विभुः न यस्य देवारिषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुम् यथा नटश्चाकृतभिर्व्यचेष्टतो दुरत्ययानुक्रमणः समावतु दृग्दिक्षयो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमव्रणं वने भूतात्मभूता सुहृदः समे गतिः न विद्यते यस्य न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवायः स्वमायया तान्यनुकालमृक्षते तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपक्षिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वाङ्गमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणारडिच्छन्नचिदुष्मपाय तक्षोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि माद्रिक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो ललाय स्वांसेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मातजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यन्धर्मकामार्थविमुक्तकामा भजन्त इष्टां गतिमाप्नुवन्ति किन्त्वाशिशोराप्त्यपि देहमव्यं करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परमं परेश
मध्यात्ममाध्यात्मितयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूर अनन्तमद्यां परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदालोकाश्चराचरः नामरूपविभेदेन फल्ग्वा च कलया कृतः यथार्चिसोग्रः सवितुर्गभस्थयो निर्यान्ति सन्न्यासकृतः स्वरोचिषः तथा यतोऽहं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यङ् न स्त्री न षण्डो न पुमान् जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्या इच्छामि कालेन न यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मामनजं ब्रह्म प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहम् नमो नमस्तुभ्यं सह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणामनवाप्यवर्मणे नायं वेद स्वमात्मानं यक्षक्त्याहं धिया हतं तं दुरात्ययमाहात्म्यं भगवन्तमितोऽस्म्यहं श्रीशुकदेव उवाच गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिधाभिमानः नैते यदोपशस्त्रिपुनिर्खिलात्मकत्वात् तत्राखिलामर्मयो हरिराविराशित तं दद्वदार्पमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयः सह संस्तुवद्भिः छन्दोमयेन गरुडेन समूह्यमान चक्रायुधोऽभ्यगमदास्तु यतो गजेन्द्रः सोऽन्तश्चरस्य रुबलेन गृहीत आर्तो दृष्ट्वा गुरुत्वमतिहरिं ख उपात्मचक्रम् उच्छिप्य साम्बुजकरं गिरमाह कृच्छा नारायणाखिलगुरो भगवन्नमस्ते तं विच्छपीडितमजः सहसावतीर्य सग्राहमासु सरसः कृपजोज्वहार ग्रहाद्विपाटितमुखादरिणां गजेन्द्रं सम्पश्यतां हरिरमुमुच दुस्त्रियणाम् इति श्रीगजेन्द्रमोक्षम्। श्रीव्यासकृतपितृस्तोत्रम् जाबालिरुवाच गुरून्वद्महाभाग वेदव्यास जगद्गुरु गुरुणां तारतम्यञ्च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पिन्तु ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति यत्नातु पितरं यस्तु क्रियत्पुण्यं च कारयेत् स तप्तपुण्यफलं कोटि गुणमाप्नोत्यसंशयः। शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवं येन तुष्टावपितरं सतम्। श्रीरुचिकृतपितृस्तोत्रम्। रुचिरुवाच
अर्चितानां मूर्तानां पितॄणां दिव्यतेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तां नमस्यामि कामदां मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा ता नमस्याम्यहं सर्वान् पितॄनप्सु दधावपि नक्षत्राणां ग्रहाणां च वायज्ञोर्नभसस्तथा द्यावा पृथिव्योस्ततथा ता नमस्यामि कृताञ्जलि देवर्षीणां जनिन्त्रिश्च सर्वलोकनमस्कृताम् अक्षयस्य सदा दात्रीं नमस्याहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि सदा सोमं पितरं जागतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि प्रीतानहम् अग्निसोममयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यः यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः। श्रीब्रह्माकृतं पितृस्तोत्रम् ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधक्षम्मिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं ये लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थं स्नानं तपोहोम जयादितस्य दर्शनं महागुरोश्च गुरुवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तत्त्वान् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्मं कृत्यापि यस्तोति पितरं सुतः स ध्रुवं प्रतिधायैव प्रायश्चितं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माणि यथार्हति इति ब्रह्माकृतं पितृस्तोत्रं सम्पूर्णम्। स्वधास्तोत्रम् ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नाये भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत् स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य च श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभेच्छाद्धशतानां च पुण्यमेव न संशयः स्वधा स्वधा स्वधेत्वेवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् स्वाध्वीं पुत्रं गुणान्वितं
पितॄणां प्राणतुल्यां त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलप्रदा बहिर्गच्छ मन्मनसः पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे नित्या त्वं नित्यस्वरूपासि गुणरूपासि सुव्रते अविर्भावस्थिरो भावः सृष्टो च प्रलये तव ॐ स्वस्तिश्च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्देवे षट्प्रशस्ताश्च कर्मिणां पुरासिस्त्वं स्वधा गोपी गोलोके राधिका सखी घृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता इत्येव मुक्ताश ब्रह्मलोके च संसदि तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः तदा प्रीतिभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिता स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः सः स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत् इति ब्रह्मवैवर्तमहापुराणे प्रकृतिखण्डे ब्रह्माकृतं स्वधास्तोत्रं सम्पूर्णम्। नारायणकवच राजोवाच यया गुप्तसहस्राक्षः सवाहनरिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बभुजे श्रियं भगवस्तन्ममाख्याहि वर्म नारायणात्मकं कथः ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमनः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्रौदङ्मुखः कृतस्त्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म संह्योदभयागते पादयोर्जानुरुद्वोर्ध रुदरे हृद्यथोरसे मुखे शिरस्यानुपूर्वादो कारादिनी विन्यसेत्। ॐ नमो नारायणायति विपर्ययमथापि वा करं न्यासं ततः कुर्याद् द्वादशाक्षरविद्यया प्रणवादीयकारान्त मङ्गुल्यङ्गुष्ठपर्वसु न्यसेदृद ओङ्कारं विकारमनुमूर्धनि साकारं तु भ्रुवोर्मध्ये आकारं शिखया दशेत् वेकारं नेत्रयोर्जुञ्जा ओङ्कारं सर्वसन्धिषु मकारं मस्त्रम्युदिक्षि मन्त्रमूर्तिर्भवेदबुधः सविर्गसङ्गफलन्तं तत्सर्वदिक्षु विनिर्देशे ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिर्भिर्युतं विद्या तेजस्तपो मूर्तिं मिमं मन्त्रमुदाहरेत्। ॐ हरिविर्दध्यानं मम सर्वरक्षां नस्ताङ्गघ्रे पद्मः पतेङ्गदष्टो दरारिचर्माशिगदेषु च पाषाणदधानोष्टगुणोष्टबाहुः जलेषु मा रक्षतु मत्स्यमूर्ति यार्दो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवा मनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गष्ट्वटव्याजिमुखादिषु प्रभु पाया नृसिंहो सुरयूथपारिः विमुच्यतो यस्य महाटहासं दिशो विने दुर्यपतंश्च गर्भः रक्षत्वशो माध्वनियज्ञकल्पः
स्वदंष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटे स्वथद्विप्रवासे सलक्ष्मणोऽव्याभरताग्रजोऽस्मान् मामोग्रधर्मादखिलात् प्रामात् नारायणः पातु नरश्च हासात् दत्तस्तयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धनात् सनत्कुमारोऽवतु कामदेवार्ध यशीर्षामापथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्त कुर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पार्थपथ्याद् द्वन्द्वाद्भयादृशभो निर्जितात्मा यज्ञश्च लोकादवतात् जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रयातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रतारभ्यात् गोविन्द आसङ्गवमाप्तवेणुः नारायणप्राण उदात्तशक्तिः मर्धन्दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उदार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्य प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्ता नलतिग्ननेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धरिसेनमासु कच्छं यथावात् सखो हुताशः गदे सनिस्पर्शन विमुस्फुलिङ्गे निस्पिण्ढि निस्पिण्ढजिदप्रियासि कुष्माण्डवैनायकयक्षरक्षो भूतग्रहाचूर्णचूर्णयारिन् त्वं यातु धान प्रमथ प्रेतमात्रे पिशाच विप्रग्रहघोरदृष्टिन् दरेन्द्रविद्रावकृष्टपूरितो भीमस्वनुर्हृदयानि कम्पयन् त्वन्तिग्मधारा शिवराशिसैन्य मीश प्रयुक्तो मम छिन्धि छिन्धि चर्मञ्च चन्द्र छायद्विषामन् द्विषामघोनां हरपापचक्षुषां यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो निभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो होभ्य एव वा सर्वाण्येतानि भग्नाम रूपांस्त्रकीर्तिनाथ प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्र तोभश्छन्दोमयः प्रभु रक्षत्वशेषः कृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरे नाम रूपयानायुधानि नः बुद्धिन्द्रियमनः प्राणान् पान्तु पार्षदभूषणः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्यनानेन नः सर्वे यान्तु न समुमाद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषाणायुद्धलिङ्गाख्या धत्ते शक्ति स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुः दिक्षुर्ध्वमनदः समान्ता दन्तर्बहिर्भगवान् नरसिंहः प्रहापयां लोकभयं स्वनेन ग्रहस्थसमस्ततेजः मघवन्नीदमाख्यातं वर्मनारायणात्मकं विजयस्य जसाञ्जेन दंशितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदावां संस्पृशे सद्यः साध्वसात् स विमुच्यते न कुतश्चित् भयं तस्य विद्याधारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्या पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणयां स्वाङ्गं
जाहो स मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययो चित्ररथः स्त्रीर्भिः वृतो यत्र द्विजक्षयः गगनान्यपततः सद्यः स विमानो हवाक्स्थिरः स वालखिल्यवचनां दस्थिन्यादाय विस्मितः प्राच्यस्य प्राचि सरस्वत्यां स्नात्वा धाम स्वमन्वगात्। श्रीशुक उवाच यः इदं शृणुयात् काले यो धारयति चादृतः नं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात्। एतां विद्यामधिगतो विश्वरूपाश्च कृतुः त्रैलोक्यलक्ष्मी बुभुजे विनिर्जित्य मृधेशुरान्।